युयुधुस्संयुगे देव्या युयुधुस्संयुगे देव्या युयुधुस्संयुगे देव्या सह तत्र महासुराः सह तत्र महासुराः सह तत्र महासुराः युयुधुस्संयुगे देव्या सह तत्र महासुराः युयुधुस्संयुगे देव्या सह तत्र महासुराः युयुधुस्संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु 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 रथानां दन्तिनां तथा रथानां दन्तिनां तथा रथानां दन्तिनां तथा कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा युयुधुस्संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा युयुधुस्संयुगे देव्या सह युयुधुस्संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा युयुधुस्संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा युयुधुस्संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतयुद्धे हयानां च वृतो युद्धे तत्र महिषासुरः तत्राभून्महिषासुरः तत्राभून्महिषासुरः हयानां च वृतयुद्धे तत्र महिषासुरः हयानां च वृतो युद्धे तत्राभून्महिषासुरः हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च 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 शक्तिभिर्मुसलैस्तथा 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 तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा हयानां च वृतयुद्धे तत्र भून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा हयानां च वृतयुद्धे तत्र भून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुस्संयुगे देव्या युयुधुस्संयुगे देव्या युयुधुस्संयुगे देव्या खड्गैः परशुपट्टिशैः खड्गैः परशुपट्टिशैः खड्गैः परशुपट्टिशैः युयुधुस्संयुगे देव्या खड्गैः परशुपट्टिशैः युयुधुस्संयुगे देव्या खड्गैः परशुपट्टिशैः युयुधुस्संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुःशक्तिः केचित् केचिच्च चिक्षुपुःशक्तिः केचिच्च चिक्षु पुष् पुष्शक्तिः केचिच्च चिक्षुपुच्चिक्षी केचिच्च चिक्षुपुःशक्तिः केचिच्च चिक्षु पुष् पुष्शक्तिः चिक्षुपुःशक्तिः केचिच्च चिक्षु पुष्शक्तिः चिक्षुपुष् सिंगल वर्ड चिक्षुपुःशक्तिः केचिच्च चिक्षु पुष् केचिच्च चिक्षुपुःशक्तिः चिक्षपुष्शक्तिः चिक्षुपुष्शक्तिः केचिच्च चिक्षुपुःशक्तिः केचिच्च चिक्षुपुष्शक्तिः केचिच्च केचिच्च चिक्षुपुष्शक्तिः चिक्षुपुःशक्तिः కేచిచ్చ చిక్షుపుశక్తిః క్షూ లేదు క్షీ ఉన్నట్టుంది గురుగారు చిక్షుపుశక్తిః ఓకే ఐ విల్ రిపీట్ యూ కేచిచ్చ చిక్షుపుశక్తిః కేచిత్ పాశాంస్తథా పరే
केचित् पाशांस्तथा परे केचिच्च चक्षुपुष्शक्तिः केचित् पाशांस्तथा परे केचिच्च चक्षुपुष्शक्तिः केचित् पाशांस्तथा परे युधसंयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चक्षुपुष्शक्तिः केचित् पाशांस्तथा परे युधसंयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चक्षुपुष्शक्तः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु देवीं खड्गप्रहारैस्तु देवीं खड्गप्रहारैस्तु खड्गप्रहारैस्तु देवीं खड्गप्रहारैस्तु देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः तेतां हन्तुं प्रचक्रमुः तेतां हन्तुं प्रचक्रमुः देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि सापि देवी ततस्तानि सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका शस्त्राण्यस्त्राणि चण्डिका शस्त्राण्यस्त्राणि चण्डिका सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलैव प्रचिच्छेद लीलयैव प्रचिच्छेद लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी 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 लीलैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी निजशस्त्रास्त्रवर्षिणी शस्त्रास्त्रवर्षिणी निजशस्त्रास्त्रवर्षिणी लीलैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी अनायस्तानना देवी अनायस्तानना देवी स्तूयमानासुरर्षिभिः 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 अनायस्तानना देवी स्तूयमानासुरर्षिभिः अनायस्तानना देवी स्तूयमाना सुरर्षिभिः अनायस्तानना देवी स्तूयमाना सुरर्षिभिः लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी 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 अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चैश्वरी शस्त्राण्यस्त्राणि चेश्वरी मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चैश्वरी मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि
माहेश्वरी सोऽपि क्रुद्धो धृतसटो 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 देव्या वाहनकेसरी देव्या वाहनकेसरी देव्या वाहनकेसरी सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी सोऽपि क्रुद्धो धृतसटो देव्या वाहन सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चैश्वरी सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी मुमोचासुरदेहेषु शस्त्राण्यस्त्राण्येश्वरी सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु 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 वनेष्विव हुताशनः वनेष्विव हुताशनः वनेष्विव हुताशनः चचारासुरसैन्येषु वनेष्विव हुताशनः चचारासुरसैन्येषु वनेष्विव हुताशनः चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च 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 युध्यमानारणेऽम्बिका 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 निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका निःश्वासान्मुमुचेयांश्च निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका चचारासुरसैन्येषु चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमाना रणेऽम्बिका चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमानारणेऽम्बिका तयेव सद्यः सम्भूता तयेव सद्यः सम्भूता तयेव सद्यः सम्भूता गणाश्शतसहस्रशः गणाश्शतसहस्रः सहस्रशः गणाश्शतसहस्रशः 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 तयेव सद्यः सम्भूता गणाश्शतसहस्रशः तयेव सद्यः सम्भूता गणाश्शतसहस्रशः तयेव सद्यः सम्भूता गणाश्शतसहस्रशः युयुधुस्ते युयुधुस्ते परशुभिर् भिन्दिपालासि पट्टिशैः भिन्दिपालासि पट्टिशैः युयुधुस्ते परशुभिर्बिन्दिपालासि पट्टिशैः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः युयुधुस्ते परशुभिर्भिन्दिपालासि परशुभिर् पट्टिशैः there is no महाप्राणम परशुभिर्भिन्दिपालासि पट्टिशैः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः युयुधुस्ते
परशुभिर्भिन्दिपाला ईधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः ईधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः त एव सद्यः सम्भूता गणाः शतसहस्रशः ईधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः तयेव सद्यः त एव सद्यः सद्यः सम्भूता गणाः शतसहस्रशः ईधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः त एव सद्यः सम्भूता गणाः शतसहस्रशः ईधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः देवी शक्त्युपबृंहिताः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पटहान् अवादयन्त पटहान् गणाः शङ्खांस्तथा परे गणाः परे अवादयन्त पटहान् गणाः शङ्खांस्तथा परे अवादयन्त पटहान् गणाः शङ्खांस्तथा परे नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पटहान् गणाः शङ्खांस्तथा परे नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पटहान् गणाः शङ्खांस्तथा परे नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्त पटहान् गणाः शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये मृदङ्गांश्च मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे तस्मिन् युद्धमहोत्सवे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः मृदङ्गांश्च दैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः मृदङ्गांश्च दैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् खड्गादिभिश्च शतशो निजघानमहासुरान् Don't stop it, go all the way. खड्गादिभिश्च शतशो निजघानमहासुरान् खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान्
घण्टास्वनविमोहितान् घण्टास्वनविमोहितान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् पातयामास पातयामास चैवान्यान् घण्टास्वनविमोहितान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् खड्गादिभिश्च शतशो निजघानमहासुरान् खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् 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 खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत बद्ध्वा चान्यान्नकर्षयत् बद्ध्वा चान्यानकर्षयत बद्ध्वा चान्यानकर्षयत् बद्ध्वा चान्यानकर्षयत् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृता तीक्ष्णैः केचिद्विधा कृता तीक्ष्णैः कृतास्तीक्ष्णैः केचिद्विधा कृतास्तीक्ष्णैः केचिद्विधा कृतास्तीक्ष्णैः केचिद्विधा कृतास्तीक्ष्णैः केचिद्विधा कृतास्तीक्ष्णैः केचिद्विधा कृतास्तीक्ष्णैः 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 खड्गपातैस्तथा परे खड्गपातैस्तथा परे खड्गपातैस्तथा परे केचिद्विधा कृता तीक्ष्णः खड्गपातैस्तथा परे केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे तीक्ष्णैः खड्गपातैस्तथा परे विसर्गरुलो केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णः खड्गपातैस्तथा परे असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपाशैस्तथा परे असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोधिता निपातेन विपोधिता निपातेन गदया भुविशेरते गदया भुविशेरते गदया भुविशेरते विपोधिता निपातेन गदया भुविशेरते विपोधिता निपातेन गदया भुविशेरते विपोधिता निपातेन गदया भुविशेरते वेमुश्च केचिद्रुधिरम् वेमुश्च केचिद्रुधिरम् वेमुश्च केचिद्रुधिरम् वेमुश्च केचिद्रुधिरम् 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 वेमुश्च केचिद्रुधिरम् वेमुश्च केचिद्रुधिरम् वेमुश्च केचिद्रुधिरम् मुशलेन भृशं हताः मुसलेन भृशं हताः मुसलेन भृशं हताः मुसलेन भृशं हताः वेमुश्च केचिद्रुधिरम् मुसलेन भृशं हताः वेमुश्च केचिद्रुधिरम् मुसलेन भृशं हताः
वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः विपोधिता निपातेन गदया भुविषेदते वेमुश्च केचिद्रधिरं मुसलेन भृशं हताः विपोधिता निपातेन गदया भुविशेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः विपोधिता निपातेन गदया भुविशेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ केचिन्निपतिता भूमौ केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसे भिन्नाः शूलेन वक्षसि भिन्नाः शूलेन वक्षसि केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसे केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराश्ररौघेन निरन्तराक्षरौघेण निरन्तराक्षरौघेण कृताः केचिद्रणाजिरे कृताः केचिद्रणाजिरे कृताः केचिद्रणाजिरे निरन्तराश्ररौघेन कृताः केचिद्रणाजिरे निरन्तराक्षरौघेण कृताः केचिद्रणाजिरे निरन्तराक्षरौघेण कृताः केचिद्रणाजिरे केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसे निरन्तराश्ररौघेन कृताः केचिद्रणाजिरे केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराक्षरौघेण कृताः केचिद्रणाजिरे केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराक्षरौघेण कृताः केचिद्रणाजिरे केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसे निरन्तराश्ररौघेन कृताः केचिद्रणाजिरे श्येनानुकारिणः प्राणान् सैन्येन यम येन श्येनानुकारिणः प्राणान् येनानुकारिणः प्राणान् येनानुकारिणः प्राणान् मुमुचिस्त्रिदशार्दनाः मुमुचुस् मुमुचुस् मुमुचिस्त्रिदशार्दनाः मुमुचिस्त्रिदशार्दनाः श्येनानुकारिणः प्राणान् मुमुचिस्त्रिदशार्दनाः श्येनानुकारिणः प्राणान् मुमुचिस्त्रिदशार्दनाः केषांश्चिद्बाहवच्छिन्ना केषांश्चिद्बाहवश्छिन्ना केषाञ्चिद्बाहवश्छिन्ना छिन्नग्रीवास्तथा परे छिन्नग्रीवास्तथा परे छिन्नग्रीवास्तथा परे छिन्नग्रीवास्तथा परे छिन्नग्रीवास्स छिन्नग्रीवास्तथा परे छिन्नग्रीवास्तथा परे Recording in progress. श्येनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषांचिद्बाहवच्छिन्ना छिन्नग्रीवास्तथा परे అయిపోయింది కదా మనకి శిరాంసిపేతురన్యేషాం शिरांसि पेतुरन्येषा అన్యేషాం शिरांसि पेतुरन्येषां शिरांसि पेतुरन्येषाम् అన్యే మధ్యే విదారితాః अन्ये मध्ये विदारिताः अन्ये मध्ये विदारिताः शिरांसिपेतुरन्येषाम् अन्ये मध्ये विदारिताः शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारिताः शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे विच्छिन्नजङ्घास्त्वपरे त्वपरे विच्छिन्नजङ्घास्त्वपरे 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 पेतुरुर्व्यां महासुराः पेतुरुर्व्यां महासुराः पेतुरुर्व्यां महासुराः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः विच्छिन्नजङ्घास्त्वपरे
पेतुरुर्व्यां महासुराः विच्छिन्नजङ्गास्त्वपरे पेतुरुर्व्यां विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः शिरांसि पेतुरन्येषां मन्ये बद्धे विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः शिरांसि पेतुरन्येषां मन्ये बद्धे विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः शिरांसि पेतुरन्येषां मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणाः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः केचिद्देव्या द्विधा कृताः केचिद्देव्या द्विधा कृताः एकबाह्वक्षिचरणाः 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 केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि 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 पतिताः पुनरुत्थिताः छिन्नेऽपि चान्ये शिरसि शिरसि पतिताः पुनरुत्थिताः पतिताः पुनरुद्धिता ताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुधुर्देव्या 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 गृहीतपरमायुधाः गृहीतपरमायुधाः कबन्धायुधुर्देव्या गृहीतपरमायुधाः कबन्धायुधुर्देव्या गृहीतपरमायुधाः कबन्धायुधुर्देव्या गृहीतपरमायुधाः कबन्धायुधुर्देव्या गृहीतपरमायुधाः कबन्धायुधुर्देव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र ननृतुश्चापरे तत्र युद्धे तु जलयाश्रिताः युद्धे तु जलयाश्रिताः ननृतुश्चापरे तत्र युद्धे तु जलयाश्रिताः ननृतुश्चापरे तत्र युद्धे तु जलयाश्रिताः कबन्धायुधुर्देव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र युद्धे तु जलयाश्रिताः कबन्धायुधुर्देव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र युद्धे तु जलयाश्रिताः कबन्धायुधुर्देव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र युद्धे तु जलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशक्तृष्टिपाणयः कबन्धाश्छिन्नशिरसः खड्गशक्तृष्टिपाणयः खड्गशक्तृष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो
तिष्ठ तिष्ठेति भाषन्तो तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः देवी मन्ये महासुराः देवी मन्ये महासुराः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः तिष्ठ तिष्ठेति भाषन्तो तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः कबन्धाश्छिन्न शिरसः खड्गचक्तृष्टे पाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः कबन्धाश्छिन्न शिरसः खड्गचक्तृष्टे पाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः कबन्धाश्छिन्न शिरसः खड्गचक्तृष्टे पाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरधनागाश्वैः पातितैरधनागाश्वैः असुरैश्च वसुन्धरा असुरैश्च वसुन्धरा असुरैश्च वसुन्धरा पातितैरधनागाश्वैरसुरैश्च वसुन्धरा नागाश्वैरसुरैश्च वसुन्धरा पातितैरधनागाश्वैरसुरैश्च वसुन्धरा पातितैरधनागाश्वैरसुरैश्च वसुन्धरा पातितैरधनागाश्वैरसुरैश्च वसुन्धरा अगम्य सा भवत्तत्र अगम्य सा भवत्तत्र अगम्य सा भवत्तत्र यत्र भूत्समहारणः यत्र भूत्समहारणः यत्र भूत्समहारणः अगम्य सा भवत्तत्र यत्र भूत्समहारणः अगम्य सा भवत्तत्र यत्र भूत्समहारणः अगम्य सा भवत्तत्र यत्र भूत्समहारणः पातितैरधनागाश्वैरसुरैश्च वसुन्धरा अगम्य सा भवत्तत्र यत्र भूत्समहारणः पातितैरधनागाश्वैरसुरैश्च वसुन्धरा अगम्य सा भवत्तत्र यत्र भूत्समहारणः पातितैरधनागाश्वैरसुरैश्च वसुन्धरा अगम्य सा भवत्तत्र यत्र भूत्समहारणः शोणितौघा महानद्यः शोणितौघा महानद्यः सद्यस्तत्र प्रसस्रुवुः सद्यस्तत्र प्रसस्रुवुः सद्यस्तत्र प्रसस्रुवुः सद्यस्तत्र प्रसस्रुवुः शोणितौघा महानद्यः सद्यस्तत्र प्रसस्रुवुः शोणितौघा महानद्यः सद्यस्तत्र प्रसस्रुवुः शोणितौघा महानद्यः सद्यस्तत्र प्रसस्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां वारणासुरवाजिनां मध्ये चासुरसैन्यस्य वारणासुरवाजिनां मध्ये चासुरसैन्यस्य वारणासुरवाजिनां शोणितौघा महानद्यः सद्यस्तत्र प्रसस्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां शोणितौघा महानद्यः सद्यस्तत्र प्रसस्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां शोणितौघा महानद्यः सद्यस्तत्र प्रसस्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यं मसुराणां तथाम्बिकां क्षणेन तन्महासैन्यमसुराणां तथाम्बिकां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ने क्षयै यथावह्निः निन्ने क्षयै यथावह्निः स्तृणुदारुमहाचयम् निन्ने क्षयै यथावह्निस्तृणदारुमहाचयम् निन्ने क्षयै यथावह्निस्तृणदारुमहाचयम् निन्ने क्षयै यथावह्निस्तृणदारुमहाचयम् क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ने क्षयै यथावह्निस्तृणदारुमहाचयम् क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ने क्षयै यथावह्निस्तृणदारुमहाचयम्
क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्नेक्षयै यथावन्यस्तृणदारु महाचयम् स च सिंहो महानादः वुत्सुजन्धुतकेसरः स च सिंहो महानादमृत्सुजन्धुतकेसरः स च सिंहो महानादमृत्सुजन्धुतकेसरः शरीरेभ्यो मरारीणाम् आसूनिव विचिन्वते शरीरेभ्यो मरारीणामसूनिव विचिन्वते स च सिंहो महानादमृत्सुजन्धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वते स च सिंहो महानादमृत्सुजन्धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वते स च सिंहो महानादमृत्सुजन्धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वते देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषान्तु शुर्देवाः पुष्पवृष्टिमुचो दिवीं यथैषान्तु शुर्देवाः पुष्पवृष्टिमुचो दिवीं देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषान्तु शुर्देवाः पुष्पवृष्टिमुचो दिवीं ॐ देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषान्तु शुर्देवाः पुष्पवृष्टिमुचो दिवीं ॐ Recording in progress. युधसंयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च ऋतो युद्धे तत्र भून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युधसंयुगे देव्या खड्गैः प्रशुपट्टिशैः केचिच्च चिक्षुपुश्चिक्तेः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रतिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मोचासुरदेहेषु शस्त्राण्यस्त्राणि चैश्वरे सोऽपि क्रुद्धो देव्या वाहनकेसरे चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुचेयांश्च युध्यमानारणेऽम्बिका तयैव सद्यः सम्भूता गणाः शतसहस्रशः युधुस्ते पर्षविर्भिन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी चिक्त्रप्रबृंहिताः अवादयन्त पडहान् गणाः शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च चतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तेक्ष्णैः खड्गपातैस्तथा परे विपोधितानि पातेन गदया भुविषेरते वेमुश्चक्रे चिद्रुधिरं मुशलेन भुजं मताः विपोधितानि पातेन गदया भुविषेरते वेमुश्चिक्के चिद्रुधिरं मुसलेन भुजं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसे निरन्तराश्रौघेन कृताः केचिद्रणाजिरे
श्रेणानुकारिणः प्राणान् मुमुचिस्त्रिदशार्दनाः केषांश्चिद्बाहवच्छिन्ना छिन्नग्रीवास्तथा परे श्रेणानुकारिणः प्राणान् मुमुचिस्त्रिदशार्दनाः केषांचिद्बाहवच्छिन्ना छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुर्व्यामहासुराः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुधर्देव्या गृहीतपरमायुधाः नन्दुतुश्चापरे तत्र युद्धे तूल्यतयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशिक्तृष्टिपाणयः कबन्धाच्छिन्न शिरसः खड्गशिक्तृष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरधनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्र भूत्समारणः शोणितौघा महानद्यः सद्यस्तत्र प्रसस्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिकां निन्नेक्षये यथा वह्निस्तृणदारु महाचयम् स च सिंहो महानादमुत्सृजन्धृतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वते देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैशान्तु सुरदेवाः पुष्पवृष्टिमुचो दिवीम् ॐ सत्याः सन्तु यजमानस्य कामाः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां साङ्गायै सायुधायै सपरिवारायै सर्वात्मिकायै लक्ष्मीबीजाधिष्ठात्र्यै श्रीमहालक्ष्म्यै नमः ॐ श्रीगुरुभ्यो नमः ॐ श्रीमात्रे नमः।